ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। अद्य वयं गत दिवसे प्रस्तार क्रमे द्वादशाक्षर जगति जागत पाद तत्र केचन भेदा पठिताः यथा स्रग्विणी एतत् तोटकं सह स्रग्विणीरः भुजंग प्रयातम यह तत्रैव द्रुत विलंबितं वृत्तम् अस्ति। द्रुत विलंबित वृत्तस्य लक्षणम् उच्यते द्रुत विलंबितं नभो भरौ। द्रुत विलंबितं नभो भरौ अत्र द्वादशाक्षराणि सन्ति अतः जागतः पादः अस्ति। तत्र एषः एकः भेदः। तदर्थं वयं छन्दोरचनायाः आरम्भं कुर्मः। तस्य प्रथमं छन्दः एवं भवति। पठत पृच्छत गच्छत मंदिरं कुरुत संस्कृत भाषण साधना वचन सौष्ठव मानय जीवने शृणुत भो मनुजा मम वंदनम्। अत्र द्रुत विलंबित वृत्तम् अस्ति। यथा वयं पठन्तः स्मः यत् छन्दसः केचन भागाः भवन्ति। तत्र प्रथमम् अक्षरज्ञानं, मात्राज्ञानं, गणज्ञानम्, अनन्तरं प्रकारज्ञानं, तस्य प्रस्तारज्ञानं, तस्य छन्दोगणितम् इति एवं प्रकारकं षट् अंगानि प्रत्येकं छन्दः वयं जानीमः। तत्र इदं द्वादशाक्षरात्मकं द्रुतविलम्बितं। द्रुतविलम्बिते द्वादशाक्षराणि भवन्ति। गत दिवसे वयं पठितवन्तः छन्दशास्त्रस्य विस्तरेण अध्ययनं कृतवन्तः। छन्दः विषयक वस्तूनां वैश्विक ज्ञानकोशे वयम् अध्ययनं कृतवन्तः। तत् किमस्ति? छन्दः
अत्र भवती एतावत्पर्यन्तं पठितवती आसीत्। न तत्र सुलोचना श्लोकम्। जी। आमां महोदय। हाँ, आम् इमम् इतः एकवारं पुनः पठतु। आं पठामि। कृष्णराज भोपाल विरह तापम सहमाना नायिका मन्मथं प्रत्येव वदति। कविश्छन्दो मय्या वाण्या भूपतेः यशो वर्णयति। एवमेवात्र नानाछन्दोभिः राज्ञो कीर्तिवर्णिता। आचार्यवर्धनः शोकः श्लोकत्वमागतः इति मानिषादां छन्दोवाणीं वाल्मीकेरुदाहरति। तेन हि शोकभावभिव्यञ्जकं काव्यं छन्दसोपनिबद्धं खलु। फनं विस्तृतार्थप्रकारक। क्षणमेकम्। पठ्यतां कुत्र अस्ति एतत्? विस्तृतार्थप्रकाशकसूत्रमिभतया छन्दः प्रवर्तते लोके। भगवान् व्यासः पुराणानि, महाभारतं वाल्मीकिः, रामायणं कुमारिलभट्टाः वार्तिकश्च अनुष्टुप् छन्दसा उपन्यवर्णम्। कवयो दार्शनिकाश्च सागरायमाणार्थसन्दोहं छन्दःशरीरीकुर्वन्तीति नो सन्देहः। धारणानुकूल्यं पद्यानां कण्ठस्थीकरणं न गद्यानामिव दुःशकम्। पठनावसर एव हृद्गतानि भवन्ति तानि। अत एव ज्योतिषग्रन्था अन्येव छन्दसोपनिबद्धा वर्तन्ते। रुच्युत्पादकता छन्दोपनिबद्धानां कृतीनां पठनोन्मुखता सुलभतया सम्भवति। अत एव सुहृदयानां ग्रहणमिव कवीनां निर्माणे प्रवृत्तिरपि पद्यकाव्यस्य प्राचुर्येण दृश्यते। अथ गाम्भीर्यसम्पादनार्थमपि तद्विच्य प्रयुज्यते छन्दः। अभिज्ञानशाकुन्तले भर्तृकुलप्रस्थिताम् आपन्नस्त्वां शकुन्तलां महर्षिः काश्यपः इष्टजनांशापरेण ऋक्छन्दसा आशास्ते। अमी वेदीं परितः कलृप्ततृष्णयाः समिद्वन्तः प्रान्तस्तीर्णदर्भाः अपघ्नन्तो दुरितं हव्यगन्धैः वैतानां त्वाम् अह्नयः पावयन्तु इति। वर्णगुणफलनिर्णयः। छन्दसां सुप्रयोगेषु वर्णगणफलज्ञानपूर्वको वर्तते। काव्यं कल्पान्तरे अपि कीर्तिप्रदायी भवतीत्ययः कविप्रयुक्ता वर्णमयाः शब्दा निर्मलाः शुभफलदा भवेयुरिति काव्योपदेशः। आकारादिक्षकारान्तवर्णाः केचन शुभदाः केचनाशुभदा इति पूर्वाचार्याणां सिद्धान्तः। वृत्तरत्नाकरस्य नारायणभट्टस्य
भट्टकृतव्याख्यायां वर्णफलानां विषये आचार्यभामह मतस्योल्लेखो वर्तते। तथा हि अवर्णात् सम्पत्तिर्भवति मुदिवर्णादधनसता यवर्णात् ख्यातिः सरसः समृद्ध सम- समृवर्णाद्रहितात् तथा हेचः सौख्यं घ्नन् रहितादक्षरणतात् रहितात् रग रगणतात् हाँ, पदादौ विन्यासाद् भरवः लहाः विरहितात् तथा कः खो गो घश् लक्ष्मी वितरति विष वियशो यस्तथा च सुखं छः प्रति प्रीतिं जो मित्रलाभं भयमरणकरौ झयों ठठों खेददुःखे दुः शोभाम्भो विशोभां विभ्रमणमथ च नस्तः सुखं यस्य युध्यं दोधः सौख्यं मुदं नः सुखभयमरणक्लेशदुःखं पवर्गः यो लक्ष्मीरश्च दाहं व्यसनमय लवौषः सुखं शश्च खेदं सह सौख्यं हश्च खेदं विलयमपि च लहक्षः समृद्धिः करोति संयुक्तं चेह न स्यात् सुखमरणपटुर्वर्णविन्याससंयोगः पद्याद्यौगद्यवस्त्रे वचसि च सकले प्राकृतादौ समयोऽयं गणानामपि फलं निरूपितं छन्दः कौस्तुभे क्रमतः श्रीवृद्धिमती मृति प्रयाणरिक्तत्वरुग्यशोमोदान् यच्छन्ति फलानि गणाः भाद्यास्ते अष्टौ प्रियोक्तृभ्यः अत एव कविभिः कालिदासेन वागर्याविवेति अस्त्युत्तरस्यां दिशति च माघेन श्रियः पतिरिति भाववीणाश्रियः कुरुणामिति काव्यादौ सर्वत्र भद्रवाचका देववाचकाः शब्दाः प्रायुज्यन्त तस्मादाह भामहाचार्यः देवतावाचकाः शब्दा ये च भद्रादिवाचकाः ते सर्वे नैव नित्याः स्थूलिर्पितो गणतोऽपि च वा स्युर्लिपितो गणतोऽपि वा अक्षराणि अशुद्धानि सन्ति आमां इति स्थूलिर्पितो एतादृश गणतोऽपि वा आमां महोदय इति इति एतादृशप्रयोगे लिपितो न दोष इति तस्याभिप्रायः वर्णफलफलानामाधारभूतेऽंशः कः किं वा प्रमाणम् इति तु निश्चप्रचम् निश्चप्रचं वक्तुं नैव शक्यते अथाप्येव मोहितुं शक्यं यत् काचन प्राचीना सरणिरासीद्यत्र शास्त्रीयबीजाक्षराणां फलदायकत्वं स्वीकृत्य तद्बीजाक्षरफलान्येव वर्णानामप्यारोपितानि छान्दः कौस्तुभे मयरसज
भणसंज्ञाश्छान्दस्यष्टौ गणस्त्रिवर्णाः स्युः भूम्यं भुवः निवायुव्योमार्कसुधांशुनागदेवास्ते महिजलानलान्तकाः स्वर्येमेन्दुपन्नगाः फणीश्वरेण कीर्तिता गणाष्टके अष्टदेवताः इति गणाधिदेवता निरूपिताः एवाश्च फलानां वैदिकानां तन्मूलकानां लौकिकानां च छन्दसां वाङ्मयव्यापिता अनियतरसाधारणा वरीवर्ति किञ्च न्यरस्तभग्नगैर्लान्तरैर्भिः दशभिक्षरैः समस्तं वाङ्मयं व्याप्यं त्रैलोक्यमिव विष्णुना म्यरस्तजभनगैर्ग्लान्तैर् म्यरस्तजभनगैर्लान्तैः हाँ फिर है लान्तैः एभिर्दशभिरक्षरैः येभिर्दशभिरक्षरैः समस्तं वाङ्मयं व्याप्तं त्रैलोक्यमिव विष्णुना अतश्छन्दे पिङ्गलाचार्य विषये वदति हम्म पिङ्गलाचार्य मगण यगण रगण सगण तगण जगण भगण नगण गुरु लघु ये एतैः दशभिः अक्षरैः सह समस्तं वाङ्मयं व्याप्तं तेन व्याप्तम् अर्थात संपूर्ण वाङ्मयं गुरुलघुमयम् अस्ति इति यथा विष्णुना त्रैलोक्यं व्याप्तं तथैव पिङ्गलेन सर्वं वाङ्मयं व्याप्तम् अतश्छन्दस्वती वाङ्मयी सारस्वत विस्तराय भूमिका विविधवृत्तानि अस्तु विविधवृत्तानि पदं चरणं तद् अर्हतीति पदं पद्यं द्विविधं वृत्तं गणैर्नियन्त्रितं तथा इन्द्रवज्रा विनियोगिनीत्यादीनि छन्दांसि द्वितीयं जातिः मात्राभिर्नियन्त्रिता यथा आर्या गीतिरित्यादीनि छन्दांसि इदं च वृत्तं समवृत्तम् अर्धसमवृत्तं विषमवृत्तम् इति भेदेन त्रिविधं भवति समवृत्तं यथा अङ्घ्रयो यस्य चत्वारस्य लक्षणलक्षिताः तच्छन्दशास्त्रतत्त्वज्ञाः समं वृत्तं प्रचक्षते अर्थात् यस्य पद्यस्य चत्वारः अपि पादाः तुल्यलक्षणेन लक्षिताः भवन्ति तच्छन्दः छन्दशास्त्रतत्त्वज्ञाः समं वृत्तं प्रवदन्ति यथा स्रग्ध्रादीनि छन्दांसि अर्धसमवृत्तं यथा प्रथमाङ्घ्रिशमो यस्य तृतीयचरणो भवेत् द्वितीयस्य तुर्यवत् वृत्तं तदर्थसमुच्यते अर्थात् यस्य पद्यस्य प्रथमपादेन समानः तृतीयपादः भवेत् अपि च द्वितीयपादश्चतुर्थः पादः भवेत् तदा अर्थसममुच्यते यथा वियोगिनी इत्यादीनि छन्दांसि विषमवृत्तं यथा यस्य पादचतुष्के अपि लक्ष्मभिन्नं परस्परं तदाहुर्विषयं वृत्तं छन्दशास्त्रविशारदाः
अर्थात यस्य पद्यस्य चतुष्वर्पि पादेषु भिन्नं भिन्नं लक्षणं सङ्घटते तदा छन्दश्शास्त्रविशारदाः विषमं वृत्तं प्राहुः। यथा चतुरु छन्दांसि यतिः पद्यानां कथनप्रसङ्गे जिह्वायाः विश्रान्तिः यत्र अपेक्षिता भवन्ति तत् स्थानमेव यतिस्थानमिति कथ्यते। यतिर्जिह्वष्टविश्रान्तिः इति यतिसामान्यलक्षणम्। विच्छेदविरामाद्यैः शब्दैरपि यतिर्ज्ञायते। काव्यादर्शकारणेन यतिविषये उक्तम्। श्लोकेषु नियतस्थाने पदच्छेदं यति विदुः तदपेतं यतिव्रष्टं श्रवणो द्विजन यथा। अर्थात श्लोकेषु निश्चिते स्थाने पदच्छेदमेव जनैः यतिर्बुध्यते। यतिरहितं यतिभ्रष्टं वा श्रवणाय उत्तेजनात्मकं भवति। अर्थात श्रुतिकटुर्भवति। विशेषः पदभङ्गे सति यति न करणीया तथा कृते सति यतिभङ्गदोषः भवति। अपि च अर्थानुसन्धाने प्रतिबन्धिका भवति। काव्येषु अर्थानुसन्धानं प्रधानं भवति। अतः यतिभङ्गदोषः न सह्यते एव। तथा नमस्तस्मै महादेवाय शशाङ्कधारिणे यतिः कुत्र भवेत् इति जिज्ञासायाम् उच्यते। छन्दसां लक्षणेषु अब्धिभूतरससूर्यादयः लौकिकसंज्ञाः साङ्केतिकरूपेण यतिं निर्दिशयन्ति। अब्धिभूतरससूर्यादीनां लोके यथा प्रसिद्धि वर्तते तथा यतिर्भवति। अर्थात लोके अब्धयः चत्वारः द्वादश सूर्याः सप्तश्वाः च प्रसिद्धाः सन्ति। एतेषां सांख्यानुगुणा यतिर्भवति। यत्र लक्षणेषु सांकेतिकशब्दाः न सन्ति अर्थात् यतिर्निर्दिष्टा नास्ति तत्र पादान्ते यतिश्चिन्तनीया उक्तश्च। अब्धिभूतरसादीनां ज्ञेयाः संज्ञास्तु लोकतः। अपि च यतिः सर्वत्र पादान्ते श्लोकार्धे तु विशेषतः इति। लघुगुरुविचारः। सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्च यः वा पादान्ते त्वसौ वक्रो ज्ञेयोऽन्यो मात्रिको ऋजुः। अर्थात अनुस्वारेण युक्ताः यथा कं खं इत्यादयः विसर्गान्ताः तथा अह कः खः इत्यादयः दीर्घाः यथा आ इ उ इत्यादयः। अत्र दीर्घग्रहणं प्लुतस्यापि उपलक्षणं वर्तते। संयोगपरकाः ह्रस्ववर्णाः यथा कृष्णः विष्णुः इत्यादिषु स्थिता रि इ इत्यादयः वर्णाः च एते सर्वे गुरवः सन्ति। अर्थात् एते गुरुसंज्ञकाः भवन्ति। अत्र विशेषः विसर्गान्तः इति कथनं जिह्वामूलीयोपमानयोः उपलक्षणम्। परं वृत्तरत्नाकरस्य टीकाकारस्तु युक्तपरश्चेति व्यञ्जनोपध्मानीय जिह्वामूलीयपरायणम् उपलक्षणम् इत्याह। चिह्नविचारः।
वक्ररेखा गुरुर्चिह्नं सरला तु लघुस्तथा गुरुरेको गकारस्तु लकारो लघुरेककः। अर्थात गुरु गुरुचिह्नं वक्ररेखा भवति। यथा लघोः तु सरला रेखा भवति। गकारः गुरुबोधकः भवति, लकारस्तु लघुबोधकः भवति। गणपरिचयः। अत्र अष्टौ गणाः भवन्ति। त्रयाणाम् अक्षराणाम् एकः एकः गणः भवति। ते च गणाः एवं प्रकारेण सन्ति: यगणः, मगणः, तगणः, रगणः, जगणः, भगणः, नगणः, सगणः। एतान् गणान् बोधयितुम् एकं लघुसूत्रम् एव वर्तते, यत्र च सर्वेषां गणानां समावेशः वर्तते। सूत्रम्: यमाता राजभानसलगा। इदस्य सूत्रं सम्यक्तया स्मरणीयं, यतो हि अत्र गणविषये सर्वम् उक्तं वर्तते। साररूपेण वदामश्चेत् इत्थं निष्कर्षः आगच्छति: गण नाम बोधकशब्दाः चिह्नानि। यगणः यमाता लघु गुरु गुरु, मगणः मातारा गुरु गुरु गुरु, तगणः ताराज गुरु गुरु लघु, रगणः राजभा गुरु लघु गुरु, जगणः जभान लघु गुरु लघु, भगणः भानस गुरु लघु लघु, नगणः नसल लघु लघु लघु, सगणः सलगा लघु लघु गुरु। अयम् एव विषयः प्रकारान्तरेण अपि कथ्यते, यथा आदिर्मध्यवसानेषु भजसा यान्ति लाघवम्, यरता लाघवं यान्ति मनो। पुनः पठतु। आदिमध्यावसानेषु। आदिमध्यावसानेषु भजसा यान्ति गौरवम्, यरता लाघवं यान्ति मनो तु गुरुलाघवम्। अर्थात क्रमेण भजसा भगणः जगणः सगणः आदि मध्यावसानेषु गौरवं यान्ति, तथैव यर्ता यगणः रगणः तगणः आदि मध्यवसानेषु लाघवं यान्ति। मगणः सर्वगुरुः, नगणश्च सर्वलघुः भवति। अन्यप्रकारेणापि श्रूयते: मास्त्रिर्गुरुस्त्रिर्लघुश्च नकारो भादिगुरुः पुनरादिर्लघुर्यः। जो गुरु मध्यगतो मध्यः सो अन्तगुरुः कथितो अन्तलघुस्तः। श्लोके एव अस्ति। लक्षणसमन्वयप्रकारः। प्राथम्येन गणपरिचयः सम्यक् अभ्यसनीयः, तदा एव वयं लक्षणेषु उदाहरणेषु वा लक्षणानां सङ्गतिं कर्तुं शक्नुमः। यथा उदाहरणरूपेण शार्दूलविक्रीडितं छन्दः स्वीकुर्मः। शार्दूलविक्रीडितछन्दः छन्दसः लक्षणम्: सूर्याश्वैर्मसजास्ततः स गुरवः शार्दूलविक्रीडितम्। पूर्वमस्मिन्नेव लक्षणे लक्षणसमन्वयं कुर्मः। सूर्याश्वैर्मसजास्ततः स गुरवः शार्दूलविक्रीडितम्। गुरु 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 मगणः अस्ति, पुनः लघु लघु गुरु, पुनः लघु गुरु गुरु लघु गुरु लघु, लघु लघु गुरु, गुरु गुरु लघु, पुनः गुरु गुरु, पुनः लघु गुरु।
यति विषये अपि लक्षणे एव पश्यामः। सूर्ये अर्थात् द्वादशाक्षरेषु यतिः पुनश्च अश्वे अर्थात् सप्तमेषु यतिः करणीया। उदाहरणं शक्यो वारयितुं जलेन हुतभुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन। द्वादशे अक्षरे यति करणीया अस्ति। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश भुक् अत्र विरामः भविष्यति यतिः। पुनः सप्त शक्यो सप्तमेषु वारयितुं जलेन हुतभुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समधो दण्डेन गोगर्दभौ व्याधिर्भेषज संग्रहैश्च विविधैर्मन्त्रप्रयोगैर्विषम् सर्वस्यौषधमस्ति शास्त्रविहितम् मूर्खस्य नास्त्यौषधम्। पुनः पठतु। आम् द्वादशे द्वादशे यति अस्ति अस्तु महोदय। और शक्यो वा सप्तसु यति एषः अस्ति द्वादश द्वादश आम् इतः सप्त द्वादश सप्त एतत् आम् एवमस्ति। शक्यो वारयितुं जलेन हुतभुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन गोगधर्भो व्याधिर्भेषजसङ्ग्रहश्च विविधैर्मन्त्रप्रयोगैर्विषमम् सर्वस्यौषधमस्ति शास्त्रविहितं मूर्खस्य नास्त्यौषधम्। अर्थः पावकः अग्निः जलेन धर्मः छत्रेण घर्म मदयुक्त घर्म घर्म आमां धर्मः क्षत्रेण मदयुक्तो हस्ति तीक्ष्णकुशेन गौरासभौ दण्डेन व्याधिः भेषजचिकित्सया विषं च विविधमन्त्रप्रयोगैः शाम्यति। इत्थं लोके सर्वस्य अपि शास्त्रविहितम् औषधम् अस्त्येव परन्तु मूर्खजनस्य लोके प्रतिकारः एव न दृश्यते। लक्षणसमन्वयप्रकारस्तु पूर्वोक्तः एव। यथा शक्यो वारयितुं जलेन हुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समधो दण्डेन गोगर्भवो व्याधिर्भेषसङ्ग्रहैश्च विविधैर्मन्त्रप्रयोगैरविषमम्। द्वादशे पुनः यति द्वादशे आमां व्याधिर्भेषजसङ्ग्रहैश्च विविधैः आरम्भात् मन्त्रप्रयोगैः। शक्यो वारयितुं जलेन हुतभुक् द्वादशाक्षरे। अस्तु शक्यो वारयितुं जलेन हुकभुक् क्षत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समधो दण्डेन गोगर्धवो व्याधिर्भेषजसङ्ग्रहैश्च विविध धर्मान्त्र मंत्र मन्त्रप्रयोगैरविषम् सर्वस्यौषधमस्ति शास्त्रविहितं मूर्खस्य नास्त्यौषधम्। इदानीम् आगतः
अस्तु। एवम् एवम् एव सर्वत्र स्वयं कल्पनीयं यति विषये अपि पूर्वोक्तक्रमः स्मरणीयः। प्रसङ्गानुगुणं छन्दः छन्दांसि अनुष्टुप् छन्दः आर्या छन्द यथा पठनीयं न महोदय? एवमेव आमां सम्यक् पठति, उपरि उपरि गमिष्यति। आम् अनुष्टुप् छन्दः आर्या छन्दः विनियोग छन्दः पुष्पिताग्रा वियोगिनी वियो वियोगिनी आमां वियोगिनी छन्दः पुष्पिताग्रा इन्द्रवज्रा छन्दः उपेन्द्रवज्रा उपजाति दोधकं रथोद्धता मौक्तिकमाला तोटकं भुजङ्गप्रयागत द्रुतविलम्बित भुजंग वंशस् प्रयातम भुजंग भुजङ्गप्रयातं प्रयातम भुजङ्गप्रयातं भुजंग प्रयातम एतस्य अर्थः अस्ति भुजंग सर्पः कथ यथा आम् गत्या चलति तथा भुजंग प्रयातम। ओ तथैव अस्तु महोदय। द्रुतविलम्बितं वंशस्थं सग्विणी प्रहर्षिणी वंशस्थतिलका छन्दः वसंत वसंत वसन्ततिलका छन्दः मालिनी पञ्चचामरं शिखरिणी हरिणी मन्दाक्रान्ता पृथ्वी शार्दूलविक्रीडितं स्रग्ध्रा पङ्क्तिः प्रवाणिका माणवकं विद्युन्माला स्त्री नारी कन्या तनुमध्या शशिवदना विद्युल्लेखा वसुमती मदलेखा कुमारललिता चित्रपदा विद्युन्माला वधूमती हंसरुत्तम समानिका वितानं हसमुखी भुजग हलमुखी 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 भुजग भुजग शिशुश्रिता शशिभृता भुजग शिशु है भुजग शिशुश्रिता अस्ति सम्यक् न लिखितम्। ओ भुजग भुजग शिशुश्रिता शिशुश्रिता अस्ति। शुद्ध विराट प्रणवनाम मयूरसारिणी रुक्मती रुक्मवती रुक्मवती अनन्तरम् अत्र चम्पकमाला मत्ता तस्यैव प्रकारः आमां तस्यैव नाम अस्ति आम् मत्ता मत्ता मनोरमा उपस्थिता सुमुखी दोधकं शालिनी वातोर्गी भ्रमरविलसिता वातोर्मी वातोर् वातोर्मी अस्ति आम् वातोर्मी भ्रमरविलसिता रथोद्धता स्वागता वृत्ता भद्रिका मौक्तिकमाला उपस्थितं चंद्रवर्त्म वंशस्थम इंद्रवंशा तोटकं पुटं प्रमुदितवदना कुसुमविचित्रा जलोद्धतगतिः विभावरी शग्विणी मणिमाला ललिता मौक्तिकदाम प्रमिताक्षरा उज्ज्वला वैश्वदेवी नवमालिनी प्रभा मालती तामरसं क्षमा चंद्रिका उत्पलिनी प्रहर्षिणी रुचिरा प्रहरणकलिका मत्तमयूरं मंजुभाषिणी चंद्रिका अपराजिता कामक्रीडा प्रभद्रकम् एला चंद्रलेखा ऋषभगलविलसितं वाणिनी
वंशपत्रपतितं हरिणी मंदाक्रांता नरकूटकम् कुसुमितलतावल्लिता मेघ मेघविस्फुजिता मेघविस्फुजिता सुवदना स्रग्धा स्रग्धा भद्रकम् अश्वलालितं मत्ता क्रीडा तन्वी क्रौञ्चपदा भुजङ्गविजृंभितं भुजङ्गविजृंभितं भुजङ्गविलसितम् अपवाहः गणस्वामिनः फलानि च मो भूमिः श्रियमातनोति य जलं वृद्धिर्न चाग्निमृतम् यो वायुः परदेशदूरगमने तव्योम शून्यं फलम् सूर्यो रुजगादधाति विपुलं भेर्दुर्यशो निर्गलम् नो निर्मलम। अच्छा निर्मलम हाँ निर्मलम नो नाकश्च सुखप्रदः फलमिदं प्राहुर्गणनानां बुधाः क्रमः गणनानां स्वरूपं देवता फलम् एकं यगणः लघु गुरु गुरु जलम देवता जलम फलम वृद्धिः गणः मगणः गुरु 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 देवता पृथ्वी फलम लक्ष्मीः तगणः गुरु गुरु लघु देवता नभः शून्यं फलम् रगणः गुरु लघु गुरु अग्निः मरणम् जगणः लघु गुरु लघु सूर्यः वृद्धि रोगः भगणः गुरु लघु लघु शशिः यशः नगणः लघु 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 सूर्य स्वर्गः सुखम् सगणः लघु लघु गुरु वायुः विदेशगमनम् एवं वयं बहुविधान् विषयान् वयं पठितवन्तः। यथा अत्र अस्ति छन्दः, अत्र किं किं पठितवन्तः? छन्दः शब्दार्थ इतिहास छन्दोबद्धानि गद्यपद्यानि वैदिक छंदांसि वैदिक छन्दांसि वेदा संख्या गायत्री छन्दः छन्दसां विवरणम् ऋग्वेद छन्दः छन्दसां विभागाः वर्ण गुण फल निर्णय त्रिविध वृत्तानि यति गुरु लघु विचार चिन्ह विचार गण परिचय लक्षण समन्वय प्रकार प्रसंगानुगुणं छन्दः छन्दांसि गण स्वामिनः फलानि च एवं एतेषाम् उद्धरणानि अपि सन्ति। कस्मात् कस्मात् कृतं शोधकार्यम् इव एतत् कृतम् अस्ति। तर्हि एतस्य सम्पूर्णम् अत्र छन्दशास्त्रम् छन्दशास्त्रस्यैव सर्वम् अस्ति। छन्दशास्त्रस्य उपवर्गाः छन्दांसि अष्टाधिकशतं छन्दांसि सन्ति। यथा अनुष्टुप् छन्दः अनुष्टुप् छन्दसः लक्षणम् उदाहरणम् एतदपि लक्षणमस्ति। पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः गुरुषष्ठं च पादानां चतुर्णां स्यादनुष्टुभिः एतत् लक्षणमस्ति। भवती एतत् सर्वं स्वीकरोतु। आम् महोदय आम् अत्र गच्छतु छन्दः इति अत्र गच्छतु। अत्र संस्कृत विकिपीडिया मध्ये छन्दशास्त्रं तत्र गत्वा पुनः एतत् करणीयम्। अत्र गन्तव्यमस्ति।
तत्र एकैकस्य छन्दशास्त्रं छन्दांसि छन्दो। एवं पृथक् पृथक् छन्दोनुशासनम्। आं महोदय। पिङ्गलः आचार्य पिङ्गल विषये और एवं तत्र बहु एतस्मिन् गच्छतु प्रायशः अष्टाधिक छन्दांसि सन्ति अत्र। अष्टाधिक छन्दांसि अत्र पश्यतु सर्वेषां लक्षणम् उदाहरणं विवरणितमस्ति। अतः तु अद्य विश्वनाथः न आगतवान्। न, कदाचित् नास्तु विश्वनाथः गृहे। विश्वनाथः चिन्तितवान् अत्र तु पठित्वा ज्ञास्यामि सर्वम्। ओ पश्यतु अत्र सर्वाणि छन्दांसि सन्ति। द्रुतविलम्बितम् अद्य पठितवती। आं महोदय। द्रुतविलम्बितं लक्षणम् उदाहरणम् अर्थः। लक्षणम् उदाहरणम् लक्षणम् उदाहरणं लक्षणम् उदाहरणम् एतदपि स्वीकरणीयम्। आं महोदय। एतदपि स्वीकरणीयम् अर्थात् इतः अपि प्रत्येकछन्दः स्वीकरणीयः। भवतु अद्यत्रैव विरामः क्रियते। अस्तु महोदय। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतङ्गमय। ॐ शान्ति शान्ति शान्तिः। शुभरात्रिः। नमो पुनर्मिलामः। नमः महोदय, पुनर्मिलामः। शुभरात्रि। नमो नमः शुभरात्रिः।